प्रिय श्रोता, अगर आज आप ये मंत्र सुन रहे हैं तो ये सिर्फ संयोग नहीं है। ये संकेत है कि आपके जीवन में धन, सौभाग्य और स्थिरता का समय आने वाला है। आंखें बंद कीजिए, एक गहरी सांस लीजिए और अपने मन की सारी चिंताएं, डर, कर्ज, रुकावटें इस क्षण बाहर छोड़ दीजिए। कल्पना कीजिए, स्वर्ग के स्वर्ण सिंहासन पर माँ लक्ष्मी कमल पर विराजमान है। उनके चरणों से स्वर्ण मुद्राओं की वर्षा हो रही है और वहीं दूसरी ओर देवताओं के कोषाध्यक्ष कुबेर अपना खजाना खोलकर उन भक्तों का नाम पुकार रहे हैं जिनके जीवन में अब अभाव नहीं बल्कि समृद्धि लिखी जा चुकी है। आज ये मंत्र आपके लिए खुला है। ये मंत्र उन लोगों के लिए है जो मेहनत तो करते हैं पर फल नहीं मिल रहा, जो धन को संभालना चाहते हैं पर धन टिकता नहीं, जो चाहते हैं कि उनका घर, व्यापार और जीवन कभी खाली ना रहे। ध्यान दीजिए, आपके भीतर एक हल्की सी कंपन शुरू हो चुकी है। ये ऊर्जा का प्रवाह है। ये संकेत है कि लक्ष्मी कुबेर की कृपा अब आपके आसपास मंडराने लगी है। लेकिन याद रखिए, ये मंत्र सिर्फ शब्द नहीं है, ये एक संजीवनी ऊर्जा है। अगर आपने इसे पूरे विश्वास, पूरी श्रद्धा और बिना किसी जल्दबाजी के सुना तो ये आपके भाग्य की दिशा बदल सकता है। इसलिए वीडियो को स्किप मत कीजिए, मन को शुद्ध रखिए, मोबाइल को एक जगह रखकर शांत मन से सुनिए, क्योंकि कहा जाता है जिसने ये मंत्र पूरे मन से पूरा 108 बार सुना है उसके जीवन में दरिद्रता ठहर नहीं पाती। अब मन को पूर्ण रूप से तैयार कीजिए, क्योंकि अब शुरू हो रहा है लक्ष्मी कुबेर का वो दिव्य मंत्र जो आपके जीवन में धन, वैभव और स्थायी समृद्धि का द्वार खोलेगा। मंत्र आरंभ। नराणां पुण्यकर्माणां यस्य संतोषवर्धनं कुबेरं तं नमाम्यहं धनधान्य समृद्धये। नराणां पुण्यकर्माणां यस्य संतोषवर्धनं कुबेरं तं नमाम्यहं धनधान्य समृद्धये। नराणां पुण्यकर्माणां यस्य संतोषवर्धनं कुबेरं तं नमाम्यहं धनधान्य समृद्धये। नराणां पुण्यकर्माणां यस्य संतोषवर्धनं कुबेरं तं नमाम्यहं धनधान्य समृद्धये। नराणां पुण्यकर्माणां यस्य संतोषवर्धनं कुबेरं तं नमाम्यहं धनधान्य समृद्धये। नराणां पुण्यकर्माणां यस्य संतोषवर्धनं कुबेरं तं नमाम्यहं धनधान्य समृद्धये। नराणां पुण्यकर्माणां यस्य संतोषवर्धनं कुबेरं तं नमाम्यहं धनधान्य समृद्धये। नराणां पुण्यकर्माणां यस्य संतोषवर्धनं कुबेरं तं नमाम्यहं धनधान्य समृद्धये। नराणां पुण्यकर्माणां यस्य संतोषवर्धनं कुबेरं तं नमाम्यहं धनधान्य समृद्धये। नराणां पुण्यकर्माणां यस्य संतोषवर्धनं कुबेरं तं नमाम्यहं धनधान्य समृद्धये। नराणां पुण्यकर्माणां यस्य संतोषवर्धनं कुबेरं तं नमाम्यहं धनधान्य समृद्धये। नराणां पुण्यकर्माणां यस्य संतोषवर्धनं कुबेरं तं नमाम्यहं धनधान्य समृद्धये। नराणां पुण्यकर्माणां यस्य संतोषवर्धनं कुबेरं तं नमाम्यहं धनधान्य समृद्धये। नराणां पुण्यकर्माणां यस्य संतोषवर्धनं कुबेरं तं नमाम्यहं धनधान्य समृद्धये। नराणां पुण्यकर्माणां यस्य संतोषवर्धनं कुबेरं तं नमाम्यहं धनधान्य समृद्धये। नराणां पुण्यकर्माणां यस्य संतोषवर्धनं कुबेरं तं नमाम्यहं धनधान्य समृद्धये। नराणां पुण्यकर्माणां यस्य संतोषवर्धनं कुबेरं तं नमाम्यहं धनधान्य समृद्धये। नराणां पुण्यकर्माणां यस्य संतोषवर्धनं कुबेरं तं नमाम्यहं धनधान्य समृद्धये। नराणां पुण्यकर्माणां यस्य संतोषवर्धनं कुबेरं तं नमाम्यहं
धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये।
नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये।
नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये।
नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये।
नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये।
नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये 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 नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये
नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। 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 नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये।
नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये।
नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये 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 नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये
नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। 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 नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये।
नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये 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 नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये
नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। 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 नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये।
नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये।
नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये। नराणां पुण्यकर्माणां यस्य सन्तोषवर्धनं कुबेरं तं नमाम्यहं धनधान्यसमृद्धये।